अथ श्रीराम रक्षा स्तोत्रम आरभ्यते विनियोगः। ओमस्य श्रीराम रक्षा स्तोत्र मंत्रस्य बुद्धकौशिक ऋषिः श्री सीता रामचंद्रो देवता अनुष्टुप छंदः सीता शक्तिः श्रीमान हनुमान कीलकम् श्रीरामचंद्र प्रत्यर्थे राम रक्षा स्तोत्र जपे विनियोगः। ध्यानम् ध्यायेता जानुबाहुं गतशरदनुसंबद्ध पद्मासनस्थम् पीतम् वासो वसानम् नवकमलदलस्पर्धिनेत्रम् प्रसन्नम् वामाङ्कारूढसीता मुखकमलमिलल्लोचनम् नीरदाभम् नानालङ्कारदीप्तम् ददतमुरुजटामण्डलम् रामचन्द्रम् चरितम् रघुनाथस्य शतकोटिपवृस्तरम् एकैकमक्षरम् पुंसाम् महापातकनाशनम् ध्यात्वा नीलोत्पलश्यामम् रामम् राजीवलोचनम् जानकी लक्ष्मणोपेतम् जटामुकुटमण्डितम् सासितूणधनुर्बाणपाणिम् नक्तम् चरान्तकम् स्वलीलया च गत्रातुम् आविर्भूतम् अजम् विभुम् राम रक्षाम् पठेत् प्राज्ञा पापग्निम् सर्वकामदाम् शिरो मे राघव पातो भालम् दशरथात्मजः कौशल्येयो दृशो पातो विश्वामित्र प्रिया श्रुते ग्राणम् पातु मखत्राता मुखम् सौमित्रि वत्सलः जिह्वम् विद्यानिधे पातो कण्ठम् भरतवन्दितः स्कन्दो दिव्यायुध पातो भुजो भुग्नेश कार्मुकः करौ सीतापतिः पातो हृदयम् जामतिक्म्यजित् मद्यम् पातु खरध्वंसी नाभिम् जाम्बवदाश्रयः सुग्रीवेश कटे पातो सक्थने हनुमत् प्रभो उरु रघोत्तम पातो रक्षा कुल विनाशकृत जानुने सेतु कृत पातो जंगे दशमुखांतकः पादो विभीषण श्रीता पातु रामोऽखिलं वपुः एतां राम बलोपेतं रक्षां यः सुकृते पठेत् सचिरायो सुखे पुत्रे विजये विनये भवेत् पाताल भूतलभ्यो मच्चारिणश्चद्मचारिणः न द्रष्टुमपि शक्तास्ते रक्षितं राम नामभिः रामेति राम भद्रेति रामचन्द्रेति वस्मरन् नरो लिप्यते पापैर्भुक्ति मुक्तिं च विन्दते जगज्जयकेत्र मन्त्रेण राम नाम्नाभिरक्षितम् यः कण्ठे धारयेत्तस्य करस्था सर्वसिद्धयः वज्रपञ्जरनामेदम् यो राम कवचम् स्मरेत् अव्याहताज्ञ सर्वत्र लभते जयमङ्गलम् आदिष्टवान् यथा स्वप्ने राम रक्षामिमाम् हरः तथा लिखितवान् प्रातः प्रबुद्धो बुद्धकौशिकः आरामः कल्पवृक्षाणाम् विराम सकलावदाम् अविराम स्त्रिलोकानाम् राम श्रीमान् सनः प्रभुः तरुणो रूपसम्पन्नो सुकुमारो महाबलो पुण्डरेक विशालाक्षो चीरकृष्णाजिनाम्बरो फलमूलाशिनो दन्तो तापसो ब्रह्मचारिणो पुत्रो दशरथस्ते सो भ्रातरो राम लक्ष्मणो शरण्यो सर्वसत्त्वानां श्रेष्ठो सर्वधनुष्मताम् रक्षाकुलनिहन्तारो त्रायेताम् नो रघुत्तमो आत्मसज्जनुषा विशुस्पृशा वक्षया शुग्नशङ्गसङ्गिनो रक्षणाय मम राम लक्ष्मण वग्रता सतिगतैव गच्छताम् सन्नद कवचे खड्गे चाप बाणधरो युवा गच्छन् मनोरथान्नश्च राम पातु स लक्ष्मणः रामो दशरथे शूरो लक्ष्मणानुचरो बले काकुस्था पुरुष पूर्ण कौसल्येयो रघुत्तमः वेदांत वेद्यो यज्ञेश पुराण पुरुषोत्तमः जानके वल्लभ श्रीमान्न प्रमेय पराक्रमः इत्येतानि जपन् नित्यं मदभक्ता श्रद्धयान्वितः अश्वमेधादिकं पुण्यं सम्प्राप्नोति न संशयः रामं दुर्वदलश्यामं पद्माक्षं पीतवाससं स्तुवन्ति नामभिर्दिव्यर्नते संसारिणौ नराः रामं लक्ष्मणपूर्वजं रघुवरं सीतापतिं सुन्दरं काकुत्स्थं करुणार्णं गुणनिधिं विप्रप्रियं धारकम् राजेन्द्रं सत्यसन्ध्यं दशरथतनयं श्यामलं शान्तमूर्तिं वन्दे लोकाभिरामं रघुकुलतिलकं राघवं रावणारिम् रामाय रामभद्राय रामचन्द्राय वेदसे रघुनाथाय नाथाय सीताय पतये नमः।
श्री राम राम रघुनंदन राम राम श्री राम राम भरताग्रज राम राम श्री राम राम करण करकश राम राम श्री राम राम शरणं भव राम राम श्री रामचंद्र चरणौ मनसा स्मरामि श्री रामचंद्र चरणौ वचसा गृणामि श्री रामचंद्र चरणौ शिरसा नमामि श्री रामचंद्र चरणौ शरणं प्रपद्ये माता रामो मत्पिता रामचंद्र स्वामी रामो मत्सखा रामचंद्र सर्वस्वं मे रामचंद्रो दयालो नान्यं जाने नैव जाने न जाने दक्षिणे लक्ष्मणो यस्य वामे च जनकात्मजा परो मारुतिर्यस्य त्वं वन्दे रघुनन्दनम् लोकाभिरामं रणरङ्गधीरं राजीवनेत्रं रघुवंशनाथं कारुण्यरूपं करुणाकरं तं श्रीरामचन्द्रं शरणं प्रपद्ये मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वा नरयोथ मुख्यं श्रीरामदूतं शरणं प्रपद्ये कोजन्तं राम रामेति मधुरं मधुराक्षरम् आरोग्य कविता शाखां वन्दे वाल्मीकि कौकिलम् आपदापमहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम् भर्जनं भव बीजानाम् अर्जनं सुखसम्पदां तर्जनं यमदूतानां राम रामेति गर्जनम् रामो राजमणि सदा विजयते रामं रमेशं भजे रामेणां विहता निशाचरचमो रामाय तस्मै नमः रामान्नास्ति परायणं परतरं रामस्ति दासोऽस्म्यहं रामे चित्तलयस्तदा भवतु मे भो राम मामुद्धर राम रामेति रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्य राम नाम वराने इति बुद्ध कौशिक मुनि विरचितम् श्री राम रक्षा स्तोत्रम् सम्पूर्णम्।